श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिक ऋषिः अनुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता सीताशक्तिः श्रीमद् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे श्रीरामरक्षास्तोत्रजपे रक्षास्तोत्र विनियोगः ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थम् पीतं वासोवसानं नवकमलदलस्पर्दिनेत्रं प्रसन्नम् वामाङ्कारुढसीतामुख कमलमिलल्लोचनं नीरलाभम् नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकीलक्ष्मणोपेतम् जटामुकुटमण्डितम् सासितूर्णधनुर्पाणपाणिम् नक्तञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् रामरक्षां पठेत् प्राज्ञः पापग्नीं सर्वकामदाम् शिरो मे राघवः पातु भालम् दशरथात्मजः कौसल्येयो पातु विश्वामित्रप्रियः घ्राणम् पातुमखत्रात् मुखं सौमित्रिवत्सलः जिह्वाम् विद्यानिधिः पातु कण्ठम् भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेश करौ सीतापतिः पातु हृदयं जामदग्निजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेषः कटी पातु सक्तिनी हनुमत्प्रभुः ऊरु रघुतमः पातु रक्षः कुलविनाशकृत् जानुनी सेत्कृत् जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेताम् रक्षां यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलौ व्योम रिणःपद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितम् रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिम् मुक्तिम् च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचम् स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने क्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् रामः श्रीमान्सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रागेताम्नो रघुत्तमौ आत्तसज्जधनुष्याविशुस्पृशावक्ष याशु गनिशङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेय इत्येतानि जपन् नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यम् सम्प्राप्नोति न संशयः रामं दूर्वदलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्द्रिवेर्न ते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुस्त्वं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयम् श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम रामभरताग्रज श्री राम राम श्रीराम रामरणकर्कश श्री राम राम, राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालु नान्यं जाने नैव ना जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तम् श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिनम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहं। भर्जनं भवबीजानाम् अर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभियता निशाचरचमू रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरा राम रामेति रामेति रमे रामे, रामे मनोरमे सहस्रनाम तत्तुल्यम् श्रीरामनामवरानने इति श्रीबुधकौशिक ऋषिविरचितम् श्रीरामरक्षास्तोत्रम् सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु